यां ऋषयो मन्त्रकृतो मनीषिणः तन्मयीच्छन् देवास्तपसा श्रमेण तां देवीं वाचगं हविषा यजामहे सा नो ददातु सुकृतस्य लोके श्रीमन्महागणपतये नमः। अस्मिन् जयनाम संवत्सरस्य पुष्य बहुल अमावास्याम् आरभ्य माघशुद्ध द्वादशी पर्यन्तं कर्नूलु समीपस्थ गार्गेयपुरे आंध्रप्रदेशस्थ कर्नूलु नगरं कर्नूलु नगर समीपस्थ गार्गेयपुरे महाग्निचयनम् अप्तोर्यामयागः महासौरयागः प्रचलिष्यति। तत्र 20तम दिनाङ्के यागस्य संकल्पः, अनन्तरं वायव्यपशुयागः, मुखासंभरणं, यजमानस्य दीक्षा इत्यादयः भवन्ति। तिस्रो दीक्षाः इति पक्षमाश्रित्य अस्य यज्ञस्य प्रवृत्तिः। सामान्यतः सोमयागः इत्युक्ते सोमः रसः स एव प्रधानं हविः यस्मिन् यागे सः सोमयागः इति। अस्माकं श्रौतकर्मणि 7 हविस्संस्थाः 7 सोमसंस्थाः इति द्विधा विभागः दृश्यते। अग्निहोत्रं दर्शपूर्णमासौ पिण्डपितृयज्ञः नवाग्रयणम् इत्यादयो यागाः हविस्संस्थाः इत्युच्यन्ते। अग्निष्टोमम् आरभ्य अग्निष्टोमः, अत्यग्निष्टोमः, उक्थ्यः, षोडशी, अतिरात्रम्, अप्तोर्यामः, वाजपेयः इति 7 सोमसंस्थाः इत्युच्यन्ते। तत्र सोमसंस्थासु उत्तरेषु क्रतुषु अग्निः, अन्यत्र वाजपेयात्, षोडशिनः, सारस्वताच्च सत्रादिति परिभाषासूत्रानुसारेण, आपस्तम्भानां परिभाषासूत्रानुसारेण अग्निष्टोमं ज्योतिष्टोमम् अग्निष्टोमं विहाय उत्तरेषु क्रतुषु अग्निचयनं कर्तव्यम् इति सूत्रकारेण प्रतिपादितमस्ति, दर्शितमस्ति। तदनुसारेण अप्तोर्यामयागे महाग्निचयनं क्रियते। अग्निचयने अपि क्षुद्रचयनानि महाग्निचयनम् इति द्विधा विभागः अस्ति। सावित्रं, नाचिकेतं, चातुर्होत्रियं, वैश्वसृजम्, आरुणकेतकम् इत्यादीनि चयनानि क्षुद्रचयनानि इत्युक्ते एकस्मिन् दिवसे चयनस्य आरम्भः, तदानीमेव चयनानन्तरम् अग्निप्रणयनं यागः। एतानि क्षुद्राणि इत्युक्ते अल्पीयांसि स्तोकानि इत्यर्थः, न कुत्सितानि इत्यर्थः। महाग्निचयनं नाम 5 प्रस्तारेषु सहस्राणाम् इष्टकानाम् उपधानं कृत्वा तदुपरि अग्निप्रणयनं, ततः प्रभृति सोमयागः। अत्र चयनशब्देन संभरणम् इत्युच्यते। इष्टकारूपेण अग्नेरेव संभरणम्। प्रत्येकस्यामपि इष्टकायाम् अग्नेः भावना क्रियते। यथा देवता प्रतिष्ठा इति शिव विष्णुआदीनां
लिंगप्रतिमादीनां प्रतिष्ठा क्रियते तथैव अत्र मन्त्रपूर्वकम् इष्टकानाम् उपधानं तदपि श्येनाकारेण श्येनो नाम गरुडजातीयः श्येनाकारेण इष्टकानाम् उपधानं कृत्वा मन्त्रपूर्वकं तदुपरि अग्नेः प्रणयनम् तस्मात् पंचचितीकश्चेतव्यः इत्यनुसारेण पंचचितयः पंचप्रस्ताराः कोर्स इति वदन्ति पंचप्रस्तारेषु प्रत्येकस्मिन्नपि प्रस्तारे 200 इष्टकाः भवन्ति आहत्य सहस्राणि तत्र सहस्रेष्टकाः द्विसहस्रेष्टकाः त्रिसहस्रेष्टकाः इति महाग्निचयनेपि 3000 पर्यन्तम् इष्टकानाम् उपधानं विद्यते अत्र क्रियमाणः अप्तोर्यामः यागः सहस्रेष्टकाभिः उपहिताभिः क्रियमाणः यागः विशिष्य अत्र इष्टकानाम् उपधानानन्तरम् अग्नेः प्रणयनं भवति तस्मात् पूर्वमेव चरमायाम् इष्टकायां स्वयमातृणायामेव रुद्रहोमः क्रियते चरमायाम् इष्टकायां जुहोति यदा सहस्राणाम् इष्टकानां पूर्णम् उपधानं भवति सहस्रेष्टका उपधानं पूर्णः उपधानं यदा सम्पत्स्यते तदानीम् अग्निर्जातः इति अग्नेः जननम् अभवत् अग्नेः अवतारः अग्नेः आविर्भावः अभवत् इति यथा वत्सो जातस्तनं प्रेप्सति एवं वा एष एतर्हि भागधेयं प्रेप्सति इति श्रुतौ तावत् अग्नेः पूर्णचयनानन्तरम् अग्नेः आविर्भावः अभवत् अतः आविर्भावानन्तरं यथा प्राणप्रतिष्ठापनानन्तरं देवाय निवेदनं क्रियते तथैव रुद्ररूपाय अग्नये रुद्राध्याय मन्त्रैः अजापयसा होमः क्रियते त्रिधा विभागं कृत्वा तत्र सोमयागस्य अध्वरः इति अपरं नाम ध्वरः इत्युक्ते हिंसा क्रौर्यम् इत्यादयो अर्थाः भवन्ति यत्र ध्वरः नास्ति यत्र हिंसा नास्ति यत्र दोषः नास्ति सः अध्वरः यत्र स्वार्थः विद्यते तत्र अवश्यं हिंसा भवत्येव यत्र स्वार्थः नास्ति तत्र हिंसायाः प्रसक्तिरेव नास्ति यतः सोमेन देवागस्तर्पयानीति खलु वै सोमेन यजते देवानां तर्पणमेव सोमयागस्य उद्देशः भगवद्गीतासु सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्तु इष्टकामधुको इति प्रजानां सृष्टिरेव यज्ञैः सह यज्ञैर्विना अस्माकं जीवनमेव न सेत्स्यति नायं लोकोऽस्ति अयज्ञस्य कुतोऽन्यः पुरुषोत्तमा इति भगवता गीतासु प्रतिपादितं यः यज्ञेन विना जीवति तस्य इहलोकस्य फलमपि नास्ति परलोकेऽपि किमपि फलं तेन न लभ्यते इति अतः यज्ञः यज्ञेन अविनाभावः सम्बन्धः अस्ति अस्माकम् अतः अवश्यं यज्ञः अनुष्ठेयः यज्ञः नाम कः इत्युक्ते यज्ञो वै विष्णुः इति भगवतः आराधनमेव अतएव भगवता गीतासु उक्तं यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मम् अयं लोकः कर्मबन्धनः प्रत्येकं कर्म अस्मान् बध्नाति तथापि यदा तत्कर्म यज्ञार्थम् आचर्यते भगवदाराधनार्थम् आचर्यते तदानीं तदेव कर्म अस्माकं मोक्षाय सन्तोषाय अस्माकं हिताय भवति भगवत्प्रीत्यर्थ कर्मसु यज्ञस्यैव अतीव प्राशस्त्यं विद्यते अतः यज्ञः भगवदाराधनार्थम् अनुष्ठीयमानः अध्वरः इति उच्यते तथैव सौम्या खलु वा आहुतिः दिवो वृष्टिं चावयति इति सौम्या खलु वा आहुतिर्दिवो वृष्टिं चावयति इति श्रुतौ
सोमरसस्य मंत्रपूर्वकं हवनेन युलोकात् सुवृष्टिर्भविष्यति। वृष्टिः भवत्येव। सुवृष्टिर्नाम अस्माकं सस्यानाम् उपयोगाय, पानस्य उपयोगाय, अस्माकं सर्वस्य आनुकूल्याय यज् जलं भवति, यया वृष्टिया भवति सा सुवृष्टिः इत्युच्यते। अतः सोमयागस्य अनुष्ठानेन सर्वत्र सुवृष्टिप्राप्तिर्भविष्यति इति एकं फलम्। अपि च इदं जगत् अग्निशोमात्मकम्। अग्निः अन्नादः, सोमः अन्नम्। अग्निशोमयोः आराधनम् अस्मिन् सोमयागे भवति। तेन सर्वत्रापि अन्नदोषः निवर्तते। फुड पॉइजन इति यद् वदन्ति तत्र अन्नस्य दोषोऽपि निवर्तते। जग्धस्य अन्नस्य जीर्णादीनि सुशकं भवन्ति। सर्वेपि पक्तुं समर्थाः भवन्ति। सर्वेषाम् अन्नसमृद्धिः, सर्वेषाम् आरोग्यसमृद्धिः, सर्वेषाम् ऐश्वर्यसमृद्धिश्च अनेन सोमयागेन भवति। अपि च यज्ञस्य भगवदाराधनरूपत्वात् यज्ञानुष्ठानेन अस्माकं पापानां क्षयोऽपि भवति। ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणः इति सर्वेषाम् अस्माकं पापस्य परिहारोऽपि भवति। अत्र महाग्निचयने अतीव विशेषः वर्तते। वेदेः मानम् अस्माकम् आपस्तम्भ शुल्बसूत्रे विशिष्टक्रमेण दर्शितमस्ति। अपि च यत्र सहस्रेष्टकाः उपधीयन्ते शेनचितिः इत्युच्यते, सः अग्निः इत्युच्यते। अग्निमानमपि तत्र विद्यते। यथा इदानीं ज्यामेट्री इति वदामः, तस्य मूलस्वरूपम् अस्माकं शुल्बसूत्रेषु विद्यते। अतः अत्र सर्वमपि सर्वस्यापि मानं कृत्वा यागः अनुष्ठीयते। मानं विना यागः न अनुष्ठेयः इति अतीव वैशिष्ट्यरूपेण कार्त्स्येन यथा पूर्णः सम्पत्स्यते तथा सर्वात्मना अस्य यज्ञस्य अनुष्ठानं विद्यते। अस्मिन् यज्ञे सामान्यतः सोमयागे 12 स्तोत्राणि इति विद्यन्ते। 12 स्तोत्राणि विद्यन्ते, 12 शस्त्राणि विद्यन्ते। अनन्तरं सोमयागानन्तरम् अत्र विशिष्य उक्थ्यपर्याय स्तोत्राणि शस्त्राणि भवन्ति। सन्ध्याकाले 16 स्तोत्रम् इति विशिष्य अस्मिन् अतिरात्रे अप्तोर्यामे च विद्यते। एतस्मिन् वै लोक इन्द्रो वृत्रमहं साक्षात् देववज्रं भ्रातृव्याय प्रहरति इति 16 स्तोत्रस्य प्रयोजनं श्रुतौ तावत् दर्शितं। सन्ध्याकाले इन्द्रः वृत्रस्य संहारं कृतवान्। वृत्रो नाम उदरं वै वृत्रः क्षुत्खलो वै मनुष्यस्य भ्रातृव्यः। अस्माकं क्षुत्पिपासे एव शत्रवः। वृत्रो नाम अस्माकं क्षुत् अशनाय पिपासे। इन्द्रः सन्ध्याकाले वृत्रम् अहन् इत्युक्ते अस्माकं क्षुधः पिपासायाश्च अपगमः यथा भवति तथा 16 स्तोत्रे इन्द्रस्य प्रार्थना विद्यते। इन्द्रः बलाभिमानी देवता। इन्द्रस्य अनुग्रहेण सर्वासामपि प्रजानां क्षुत्पिपासयोः निवृत्तिर्भवतु, सर्वाः प्रजाः सुखेन संयुक्ताः भवन्तु इति 16 स्तोत्रस्य मुख्यः उद्देशः। अनन्तरं रात्रिपर्याये 3 पर्यायाः विद्यन्ते। अतिरात्रम् इत्युक्ते रात्रिम् अतीत्य यागः वर्तते इति। रात्रौ सोमस्य पर्यायत्रयेण सोमयागः भवति। उषःकालात् पूर्वमेव आश्विनशस्त्रम् आश्विनस्तोत्रमिति विशेषरूपेण वर्तते। तत्र आश्विनशस्त्रे 400 सहस्राणि
ऋचः भवन्ति अग्नेः उषसः इन्द्रस्य एवं बहूनां देवतानां बह्वीनां देवतानां स्तोत्राणि आश्विनशस्त्रे विद्यन्ते। आश्विनशस्त्रमपि अस्मिन् अतिरात्रे भविष्यति। अप्तोरियामयागे अतिरात्रम् अवश्यं भवत्येव। एवम् आश्विनशस्त्रानन्तरम् अप्तोरियामयागस्य 4 स्तोत्राणि 4 शस्त्राणि भवन्ति। तस्य एका कथा विद्यते। प्रजापतिः पशून् सृजता तेऽस्मात् सृष्टाः पराञ्च आयन्। प्रजापतिः पशूनां प्रजानां सृष्टिं कृतवान्। सृष्टाः पशवः प्रजाश्च प्रजापतेः सकाशात् दूरं गताः। प्रजापतिरेव पालकः। यदि प्रजाः दूरं गमिष्यन्ति ताः सर्वाः अपि भ्रष्टाः भवन्ति, सर्वाः अपि नष्टाः भवन्ति। अतः तानग्निष्टोमेन नाप्नोत्, तान् उक्थेन नाप्नोत्, तान् षोडशीनानाप्नोत्, तान् रात्र्यानाप्नोत्, तान् सन्धिनानाप्नोत्। एवं अग्निष्टोम प्रभृति अतिरात्र पर्यन्तं यानि यानि स्तोत्राणि शस्त्राणि विद्यन्ते तैः सर्वैरपि प्रजानां क्षेमं कर्तुं प्रजापतिः असमर्थः अभवत्। तदानीं सः अग्निम्, इन्द्रं, विश्वान् देवान्, विष्णुम् एवं 4 देवताः आहूय भवद्भिः अस्य यथा तथापि चिकित्सा कर्तव्या इति उक्तवान्। अग्निः प्रयत्नं कृतवान्। तेन तस्मिन् प्रयत्ने साफल्यं तस्य पूर्णतया न अलभत। अनन्तरम् इन्द्रस्यापि प्रयत्नेन साफल्यं नाभवत्। विश्वेषां देवानां प्रयत्नेनापि नाभवत्। अनन्तरं स विष्णुः 21 स्तोमेन प्रजानां क्षेमं कृतवान्। अतः यदाप्नोत् तदप्तोर्यामस्याप्तोर्यामत्वमिति विष्णुः 21 स्तोमेन सर्वासां प्रजानां क्षेमम् आप्तवान्, प्राप्तवान्, कृतवान्। अतः अप्तोर्यामः इत्युक्ते यं कामं कामयते तमेतेन आप्नोति। अस्माकं यायाः कामनाः विद्यन्ते, अपेक्षाः विद्यन्ते, सर्वासां कामनानाम् अपेक्षानां परिपूर्णार्थम् अयं यज्ञः अप्तोर्यामः इति। अतः विष्णोः स्तोत्रेणैव अस्य यागस्य परिसमाप्तिर्भवति। अस्माकं त्रिमूर्तिषु ब्रह्मा सृष्टिकर्ता, विष्णुः पालनकर्ता, रुद्रः संहारकर्ता। अत्र विष्णोः स्तोत्रेणैव अस्य यागस्य परिसमाप्तिर्भवति। अतः अस्य लोकस्य यथा पालनं भवेत्, सर्वेपि लोकाः यथा क्षेमेन युक्ताः भवेयुः, सर्वे जनाः सुखिनो भवन्तु इति यथा वदामः, सर्वासां प्रजानां सुखार्थं, क्षेमार्थं, पालनार्थं च विष्णोः स्तोत्रेण अस्य अप्तोर्यामस्य यागस्य समाप्तिर्भविष्यति। अत्र विशिष्य 6 रूपाः इष्टकाः भवन्ति। इष्टकानां प्रमाणान्यपि अतीव सूक्ष्मरूपेण विद्यते। तत्र एवमेव प्रमाणं भवेत् इति यजमानस्य अङ्गुलीक्रमेण इष्टकानां परिमाणं, वेदेः परिमाणं, अग्नेः परिमाणं सर्वमपि विद्यते। अस्य यागस्य अनुष्ठानेन अस्माकं श्रौतपरम्परायाः रक्षणं भवति, श्रौतपरम्परायाः अपि परिचयोपि भवति। अस्माकं ऋषयः ज्यामिट्री विषये कियता ज्ञानेन युक्ता इति सर्वे जनाः अपि तत्र आगत्य वेदेः मानेन, अग्नेः मानेन वेदितुम् अर्हन्ति। अनन्तरं यागस्य अनुष्ठानेन सर्वासां देवतानां प्रीतिः यथा भवति इति तदपि ज्ञातुं शक्नुवन्ति। अस्माकं ऋषीणाम् औदार्यमपि अनेन यागेन ज्ञातुं शक्नुवन्ति। एतादृशः अतीव विरलः यागः, एतादृशः यागः महता व्ययेन, महता प्रयत्नेन, महता ज्ञानेनैव कर्तुं शक्यः। एवं मान्यः हरिहरनाथ शर्माणः सपत्नीकः प्रजाहित समिति द्वारा एतं यागम् आयोजितवन्तः। सर्वे जनाः अस्य यागस्य साहाय्यं कुर्वन्तु। अनाहूतः अध्वरं गच्छेत्, आहूतः स्मार्तकर्मणि इति वाक्यं विद्यते।
स्मार्तं कर्म विवाह उपनयनं चौलम् इत्यादिषु आह्वानं विना नैव गन्तव्यं परन्तु श्रौतं कर्म यदस्ति सर्वस्य लोकस्य हिताय सर्वस्य लोकस्य क्षेमाय अतः आह्वानं विनापि अस्माभिः अवश्यं यज्ञार्थं गन्तव्यम् अयं गरुडयागः गरुडारूढस्य महाविष्णोः आराधनरूपः अयं भक्तोर्यामयागः एनं यागं सर्वे जनाः द्रष्टुम् अत्र साहाय्यं कर्तुं धनरूपेण धान्यरूपेण शारीरिक परिश्रमरूपेण सर्वेपि साहाय्यं कुर्वन्तु यागं पश्यन्तु दृष्ट्वा पुण्यभाजिनो भवन्तु सर्वेपि सकल पापक्षयमपि कुर्वन्तु आवहृतस्नानेन सकल रोगाणां विमुक्तिमपि लभन्तामिति वयम् आशास्महे अस्य यागस्य सकलविध परिपूर्णता सिद्धिरस्तु इति भगवन्तं सम्प्रार्थ्य वाचामि नमामि। हर नमः पार्वतीपतये हर हर महादेव।